ॐ ऐं ह्रीं क्लीं जोगुलाम्बाय नमः महायोगपीठे महा स्थले तुङ्गभद्रा तटे सूक्ष्मकाशां सदा संवसन्ति महायोगि ब्रह्मेश वामाङ्गसंस्था शरच्चन्द्रबिम्बाम् भज रे जोगुलाम्बा ज्वलद्रत्नवेढुर्य मुक्ता प्रवाला प्रवेयस्तगाङ्गेन कोटेरशोभा सुकाश्मीररेखा प्रवाख्याम् स्वफाले शरच्चन्द्रबिम्बाम् भजे जो गुलाम्बा स्वसौन्दर्यमन्दस्मितामिन्दुवक्त्रा रसत्कञ्जला लिप्तपद्माभनेत्रा परा पार्वतीं विद्युदाभास गात्रा शरच्चन्द्रबिम्बाम् भजे योगुमलाम्बा घनश्यामपादालसं लोकवेणीम् मनःशङ्करारामपि यूषवाणीम् शुलाक्लिष्ट सूक्ष्माघ्य पद्माभपाणिम् शरच्चन्द्र भजे जोग् मुलाम्बां सुधापूर्ण गाङ्गेय कुम्भस्तनाड्याम् स्वकट्याम् गले रत्नमुक्तावले पुष्पहाराम् शरच्चन्द्रबिम्बां भजे जोग शिवां शाङ्करीं सर्वकल्याणशीलां भवानीं भवाम्भूनिधिर्धेव्यनाका कुमारीं कुलोत्तारिणीं मादिविद्यां शरच्चन्द्रबिम्बां भजे जोगमुलाम्बा सत्किङ्किणीम् नू पुरापादपद माम् सुरेन्द्रेणमग्नेन्द्र महायोगि वृन्दैः सदा सूयमानां परं वेद विद्भिः भजे जोग्मुनाम्बाम् हरे हव्यवाहा हव्यवाहास्वरूपाम् प्रसन्नं प्रसन्नार्तिहन्त्री प्रसिद्धां महासिद्धबुद्ध्यादिवन्द्यां परेशं शरच्चन्द्रबिम्बां भजे जोगुलाम्बाम् इदं जोगुलाभ्यांष्टकं यः पठेद्वा प्रभाते निशार्देर तथा शुद्धचित्तः पृथिव्याम् परम् सर्वभोगांष्टभुक्त्या श्रियम् मुक्ति प्राप्नोति दिव्याम् प्रसिद्धः दिव्याम् प्रसिद्धा ॐ नमयते ॐ ऐं ह्रीं क्लीम् जोगुलाम्बाय नमः महायोग स्थले तुङ्गभद्रा तटे सूक्ष्मकाशां सदा संवसन्ति महायोगि ब्रह्मेश वामाङ्गसंस्था शरच्चन्द्र भजरे जो गुलाम्बा ज्वलद्रत्न मुक्ता प्रवाला प्रवेयस्तगाङ्गेन कोटेरशोभा सुकाश्मीररेखा प्रभाख्यां स्वफाले शरच्चन्द्रबिम्बाम् भजे जोगुलाम्बा स्वसौन्दर्यमन्दस्मितामिन्दुवक्त्रा रसत्कञ्जला लिप्तपद्माभनेत्रां परा पार्वतीं विद्युदाभासगात्रा शरच्चन्द्रबिम्बां भजे जो गुमुलाम्बा घनश्यामपादालसंलोकवेणीम् मनःशङ्करारामपीयूषवाणीम् शुलाक्लिष्टसूक्ष्माघ्य पद्माभपाणिम् शरच्चन्द्रबिम्बा भजे जोगुमलाम्बा सुधापूर्णगाङ्गेयकुम्भस्तनाड्याम् लसत्पीतकोशेय वस्त्रां स्वकट्याम् गले रत्नमुक्तावले पुष्पहारा शरच्चन्द्रबिम्बां भजे जोग् मुलाम्बाम् शिवां शाङ्करीं सर्वकल्याणशीला भवानीम् भवाम्भूनिधिर्धिव्यनाका कुमारीं कुलोत्तारिणीम् आदिविद्याम् शरच्चन्द्रबिम्बाम् भजे जोग्मुलाम्बा सत्किङ्किणीं नू पुरापाद महायोगिवृन्दैः सदा सूयमानां परं वेद शरच्चन्द्रबिम्बाम् भजे जोग्मुलाम्बां हरे सोदरिं हव्यवाहास्वरूपाम् प्रसन्नं प्रसन्नार्तिहन्त्री प्रसिद्धां महासिद्धबुद्ध्यादिवन्द्यां परेशं शरच्चन्द्रबिम्बां भजे जोगुलाम्बाम् इदं जोगुलाभ्यांष्टकं यः पठेद्वा प्रभाते निशार्देर तथा शुद्धचित्तः पृथिव्याम् परम् सर्वभोगांष्टभुक्त्या भुक्त्या। मुक्ति प्राप्नोति दिव्याम् प्रसिद्धः दिव्याम् प्रसिद्धा ॐ नमयते ॐ ऐं ह्रीं क्लीम् जोगुलाम्बाय नमः महायोग स्थले तुङ्गभद्रा तटे सूक्ष्मकाशां सदा संवसन्ति महायोगि ब्रह्मेश वामाङ्ग संस्था भजरे जो गुलाम्बा ज्वलद्रत्न मुक्ता प्रवाला प्रवेयस्तगाङ्गेन कोटेरशोभा सुकाश्मीररेखा प्रभाख्यां स्वफाले शरच्चन्द्रबिम्बाम् भजे जोगुलाम्बा स्वसौन्दर्यमन्दस्मितामिन्दुवक्त्रा रसत्कञ्जला लिप्तपद्माभनेत्रां परा पार्वतीं विद्युदाभासगात्रा शरच्चन्द्रबिम्बां भजे जो गुमुलाम्बा घनश्यामपादालसंलोकवेणीम् मनःशङ्करारामपीयूषवाणीम् शुलाक्लिष्ट सूक्ष्माघ्य पद्माभपाणिम् शरच्चन्द्रबिम्बा भजे जोगुमलाम्बा सुधापूर्ण गाङ्गेय कुम्भस्तनाड्यां लसत्पीतकोशेय वस्त्रां गले रत्नमुक्तावले पुष्पहारां शरच्चन्द्रबिम्बाम् भजे जोग शिवां शाङ्करीं सर्वकल्याणशीला भवानीं भवाम्भोनिधिर्धेनाका कुमारीं कुलोत्तारिणीं मादिविद्यां शरच्चन्द्रबिम्बां भजे जोग्मुलाम्बा सत्किङ्किणीं नूपुरापादपद्माम् सुरेन्द्रेणमग्नेन्द्र महायोगि वृन्दैः सदा स्तूयमानां परं वेद विद्भिः भजे जोगमुनाम्बाम् हरे सोदरिं हव्यवाहास्वरूपां प्रसन्नं प्रसन्नार्तिहन्त्री प्रसिद्धाम् महासिद्धबुद्ध्यादिबन्द्याम् परेशम् शरच्चन्द्रबिम्बाम् भजे जोगुलाम्बाम् इदम् जोगुलाभ्याम्ष्टकं यः पठेद्वा प्रभाते निशार्देर तथा शुद्धचित्तः पृथिव्याम् परम् सर्वभोगांष्टभुक्त्या श्रियम् मुक्ति प्राप्नोति प्रसिद्धः दिव्याम् प्रसिद्धा ॐ नमहिते ॐ ऐं ह्रीं क्लीं जोगुलाम्बाय नमः महायोगपीठे स्थले तुङ्गभद्रा तटे सूक्ष्मकाशां सदा संवसन्ति महायोगि ब्रह्मेश वामाङ्गसंस्था शरच्चन्द्रबिम्बाम् भजरे जो जोगुलाम्बा ज्वलद्रत्नवेढुर्य मुक्ता प्रवाला प्रवेयस्तगाङ्गेन कोटेरशोभा सुकाश्मीररेखा प्रभाक्ष्यां स्वफाले शरच्चन्द्रबिम्बाम् भजे जो गुलाम्बा स्वसौन्दर्यमन्दस्मितामिन्दुवक्त्रा रसत्कञ्जला लिप्तपद्माभनेत्रा परा पार्वतीं विद्युदापासगात्रा शरच्चन्द्रबिम्बाम् भजे योगुमुलाम्बा घनश्यामपादालसं लोकवेणीम् मनः शङ्करारामपि शुलाक्लिष्टसूक्ष्माघ्यपद्माभपाणिं शरच्चन्द्रबिम्बा भजे जोग्मुलाम्बां सुधापूर्णगाङ्गेयकुम्भस्तनाड्यां लसत्पीतकोशेय वस्त्रां स्वकट्यां गले रत्नमुक्तावले पुष्पहारां शरच्चन्द्रबिम्बां भजे जोग् शिवां शाङ्करीं सर्वकल्याणशीला भवानीं भवाम्भोनिधिरधेनाका कुमारीं कुलोत्तारिणीं मादिविद्यां शरच्चन्द्रबिम्बां भजे जोग्मुलाम्बा स सत् किङ्किणीं नू पुरापादपद्माम् सुरेन्द्रेणमग्नेन्द्र महायोगि सदा स्तूयमानां परं वेद विद्भिः भजे जोगमुनाम्बाम् हरे सोदरिं हव्यवाहास्वरूपां प्रसन्नं प्रसन्नार्तिहन्त्री प्रसिद्धाम् महासिद्धबुद्ध्यादिबन्द्याम् परेशम् शरच्चन्द्रबिम्बाम् भजे जोगुलाम्बाम् इदम् जोगुलाभ्याम्ष्टकं यः पठेद्वा प्रभाते निशार्देह तथा शुद्धचित्तः पृथिव्याम् परम् सर्वभोगांष्टभुक्त्या श्रियम् मुक्ति दिव्याम् प्रसिद्धः दिव्यां प्रसिद्धा ॐ नमयति ॐ ऐं ह्रीं क्लीं जोगुलाम्बाय नमः महायोगपीठे स्थले तुङ्गभद्रा तटे सूक्ष्मकाशां सदा संवसन्ति महायोगि ब्रह्मेश वामाङ्गसंस्था शरच्चन्द्रबिम्बां भजरे जो जोगुलाम्बा ज्वलद्रत्नवेढुर्य मुक्ता प्रवाला प्रवेयस्तगाङ्गेन कोटेरशोभा सुकाश्मीररेखा प्रवाख्यां स्वफाले शरच्चन्द्रबिम्बाम् भजे जो जोगुलाम्बा स्वसौन्दर्यमन्दस्मितामिन्दुवक्त्रा रसत्कञ्जला लिप्तपद्माभनेत्रा परा पार्वतीं विद्युदाभासगात्रा शरच्चन्द्रबिम्बाम् भजे योगुमलाम्बा घनश्यामपादालसं लोकवेणीम् मनःशङ्करारामपि यूषवाणीम् शुलाक्लिष्टसूक्ष्माघ्य पद्माभपाणिं शरचन्द्रबिम्बां भजे जोगमुलाम्बां सुधापूर्ण गाङ्गेय कुम्भस्तनाड्यां लसत्पीतकोशेय वस्त्रां स्वकट्यां गले रत्नमुक्तावली पुष्पहाराम् शरच्चन्द्रबिम्बां भजे जोग् शिवां शाङ्करीं सर्वकल्याणशीलां भवानीं भवाम्भो निधिरेव्यनाकाम् कुमारीं कुलोत्तारिणीम् मादिविद्यां शरच्चन्द्रबिम्बां भजे जोग् मुलाम्बां सत्किङ्किणीं नूपुरापाद पद् महायोगिवृन्दैः सदा सूयमानां परं वेद विद्भिः भजे जोगमृलाम्बा हरे सोदरिं हव्यवाहास्वरूपाम् प्रसन्नं प्रसन्नार्तिहन्त्री प्रसिद्धाम् महासिद्धबुद्ध्यादिवन्द्यां परेशम् शरच्चन्द्रबिम्बाम् भजे जोगमृलाम्बा इदम् जोगुलाभ्यांष्टकं यः पठेद्वा प्रभाते निशार्देर तथा शुद्धचित्तः पृथिव्याम् परम् सर्वभोगांष्टभुक्त्या श्रियम् मुक्ति प्राप्नोति दिव्यां प्रसिद्धः दिव्यां प्रसिद्धा ॐ नमयते ॐ ऐं ह्रीं क्लीं जोगुलाम्बाय नमः महायोग स्थले तुङ्गभद्रा तटे सूक्ष्मकाशां सदा संवसन्ति महायोगि ब्रह्मेश वामाङ्ग संस्था भजरे बिम्बाम् भज रे जो गुलाम्बा ज्वलद्रत्न मुक्ता प्रवाला प्रवेयस्तगाङ्गेन कोटेरशोभा सुकाश्मीररेखा प्रभाख्यां स्वफाले शरच्चन्द्रबिम्बाम् भजे जोगुलाम्बा स्वसौन्दर्यमन्दस्मितामिन्दुवक्त्रा रसत्कञ्जला लिप्तपद्माभनेत्रा परा पार्वतीं विद्युदापासगात्रा शरच्चन्द्रबिम्बां भजे जो गुमलाम्बा घनश्यामपादालसंलोकवेणीं मनःशङ्करारामपि यूषवाणीम् शुलाक्लिष्टसूक्ष्माघ्य पद्माभपाणिम् शरच्चन्द्रबिम्बा भजे जो गुमलाम्बां सुधापूर्णगाङ्गेयकुम्भस्तनाड्याम् लसत् पीत कौशेय गले रत्न मुक्तावले पुष्पहारा शरच्चन्द्र भजे जोग् मुलाम्बा शिवां शाङ्करीं सर्वकल्याणशीला भवानीम् भवाम्भो निधिर्धे कुमारीं कुलोत्तारिणीं आदिविद्याम् शरच्चन्द्रबिम्बाम् भजे जोगमुलाम्बा सत्किङ्किणीं नू पुरापादपद् मां सुरेन्द्रेग्नमग्नेन्द्र महायोगिवृन्दैः सदा सूयमानां परं वेद विद्भिः भजे जोग् हरे सोदरिं हव्यवाहास्वरूपाम् प्रसन्नं हन्त्री प्रसिद्धाम् महासिद्धबुद्ध्यादिवन्द्यां परेशम् शरच्चन्द्रबिम्बां भजे जोगुलाम्बा इदं जोगुलाभ्यांष्टकं यः पठेद्वा प्रभाते निशार्देर तथा शुद्धचित्तः पृथिव्याम् परम् सर्वभोगांष्टभुक्त्या श्रियम् मुक्ति प्राप्नोति दिव्याम् प्रसिद्धः दिव्याम् प्रसिद्धा ॐ नमय ते ॐ ऐं ह्रीं क्लीं जोगुलाम्बाय नमः महायोग स्थले तुङ्गभद्रा तटे सूक्ष्मकाशां सदा संवसन्ति महायोगि ब्रह्मेश वामाङ्ग शरच्चन्द्रबिम्बाम् भज रे जोगुलाम्बा ज्वलद्रत्नवेढुर्य मुक्ता प्रवाला प्रवेयस्तगाङ्गेन कोटेरशोभा सुकाश्मीररेखा प्रभाख्यां स्वफाले शरच्चन्द्रबिम्बाम् भजे जोगुलाम्बा स्वसौन्दर्यमन्दस्मितामिन्दुवक्त्रा रसत्कञ्जला लिप्तपद्माभनेत्रा परा पार्वतीं विद्युदाभासगात्रा शरच्चन्द्रबिम्बाम् भजे योगुमुलाम्बा घनश्यामपादालसं लोकवेणीम् मनःशङ्करारामपि यूषवाणीम् शुलाक्लिष्टसूक्ष्माघ्यपद्माभपाणिं शरच्चन्द्रबिम्बा भजे जोग्मुलाम्बां सुधापूर्णगाङ्गेयकुम्भस्तनाड्यां लसत्पीतकोशेय वस्त्रां स्वकट्यां गले रत्नमुक्तावली पुष्पहारां शरच्चन्द्रबिम्बां भजे जोग् शिवां शाङ्करीं सर्वकल्याणशीला भवानीं भवाम्भोनिधिरधेनाका कुमारीं कुलोत्तारिणीं मादिविद्यां शरच्चन्द्रबिम्बां भजे जोग्मुलाम्बा सत्किङ्किणीं नू पुरापाद पद माम् सुरेन्द्रेमग्नेन्द्र सदा स्तूयमानां परं वेद विद्भिः भजे जोगमुनाम्बाम् हरे सोदरिं हव्यवाहा स्वरूपाम् प्रसन्नं प्रसन्नार्तिहन्त्री प्रसिद्धाम् महासिद्धबुद्ध्यादिबन्द्याम् परेशम् शरच्चन्द्रबिम्बाम् भजे जोगुलाम्बाम् इदम् जोगुलाभ्यांष्टकं यः पठेद्वा प्रभाते निशार्देर तथा शुद्धचित्तः पृथिव्याम् परम् सर्वभोगांष्टभुक्त्या श्रियम् मुक्ति दिव्याम् प्रसिद्धः दिव्याम् प्रसिद्धा ॐ नमहिते ॐ ऐं ह्रीं क्लीं जोगुलाम्बाय नमः महायोगपीठे स्थले तुङ्गभद्रा तटे सूक्ष्मकाशां सदा संवसन्ति महायोगि ब्रह्मेश वामाङ्गसंस्था शरच्चन्द्रबिम्बाम् भजरे जो जोगुलाम्बा ज्वलद्रत्नवेढुर्य मुक्ता प्रवाला प्रवेयस्तगाङ्गेन कोटेरशोभा सुकाश्मीररेखा प्रवाख्यां स्वफाले शरच्चन्द्रबिम्बाम् भजे जो गुलाम्बा स्वसौन्दर्यमन्दस्मितामिन्दुवक्त्रा रसत्कञ्जला लिप्तपद्माभनेत्रा परा पार्वतीं विद्युदाभासगात्रा शरच्चन्द्रबिम्बाम् भजे योगुमुलाम्बा गणश्यामपादालसं लोकवेणीम् मनःशङ्करारामपि यूषवाणीम् तुलाक्लिष्ट सूक्ष्माघ्य पद्माभपाणिम् शरच्चन्द्र बिम्बा भजे जोगमुलाम्बा सुधापूर्ण गाङ्गेय कुम्भस्तनाड्याम् लसत्पीतकोशेय गले रत्नमुक्तावली पुष्पहाराम् शरच्चन्द्रबिम्बां भजे जोग शिवां शाङ्करीं सर्वकल्याणशीलां भवानीं भवाम्भोनिधिरधेनाका कुमारीं कुलोत्तारिणीं मादिविद्यां शरच्चन्द्रबिम्बां भजे जोग्मुलाम्बा दशत् किङ्किणीं नू पुरापाद पद माम् सदा सूयमानां परं वेद विद्भिः भजे जोगमुलाम्बाम् हरे सोदरिं हव्यवाहा प्रसन्नं प्रसन्नार्तिहन्त्री प्रसिद्धाम् महासिद्धबुद्ध्यादिबन्द्याम् परेशम् शरच्चन्द्रबिम्बाम् भजे जोगुलाम्बाम् इदम् जोगुलाभ्यांष्टकं यः पठेद्वा प्रभाते निशार्देर तथा शुद्धचित्तः पृथिव्याम् परम् सर्वभोगांष्टभुक्त्या श्रियम् मुक्तिपाप्नोति प्राप्नोति दिव्याम् प्रसिद्धः दिव्याम् प्रसिद्धा ॐ नमय ते ॐ ऐं ह्रीं क्लीं जोगुलाम्बाय नमः महायोगपीठे स्थले तुङ्गभद्रा तटे सूक्ष्मकाशां सदा संवसन्ति महायोगि ब्रह्मेश वामाङ्गसंस्था शरच्चन्द्रबिम्बाम् भज रे जोगुलाम्बा ज्वलद्रत्नवेढुर्य मुक्ता प्रवाला प्रवेयस्तगाङ्गेन कोटेरशोभा सुकाश्मीररेखा प्रभाक्षां स्वफाले शरच्चन्द्रबिम्बाम् भजे जो गुलाम्बा स्वसौन्दर्यमन्दस्मितामिन्दुवक्त्रा रसत्कञ्जला लिप्तपद्माभनेत्रा परा पार्वतीं विद्युदाभास गात्रा भजे योगुमुलाम्बा घनश्यामपादालसं लोकवेणीम् शुलाक्लिष्ट सूक्ष्माघ्य पद्माभपाणिम् शरच्चन्द्र भजे जोगमुलाम्बा सुधापूर्णगांगे गाङ्गेय कुम्भस्तनाड्याम् लसत्पीतकोशेय स्वकट्याम् गले रत्नमुक्तावले पुष्पहाराम् शरच्चन्द्रबिम्बां भजे जोग शिवां शाङ्करीं सर्वकल्याणशीलां भवानीं भवाम्भोनिधिरधेव्यनाकां कुमारीं कुलोत्तारिणीं मादिविद्यां शरच्चन्द्रबिम्बां भजे जोग् सत्किङ्किणीं नू पुरापाद पद माम् महायोगि सदा सूयमानां परं वेद विद्भिः भजे जोग हरे सोदरिं हव्यवाहा प्रसन्नं प्रसन्नार्तिहन्त्री प्रसिद्धाम् महासिद्धबुद्ध्यादिवन्द्याम् परेशम् शरच्चन्द्रबिम्बाम् भजे जोगुलाम्बाम् इदम् जोगुलाभ्यांष्टकं यः पठेद्वा प्रभाते निशार्देर तथा शुद्धचित्तः पृथिव्याम् परम् सर्वभोगांष्टभुक्त्या श्रियम् मुक्ति प्राप्नोति दिव्याम् प्रसिद्धः दिव्याम् प्रसिद्धा ॐ नमयति ॐ ऐं ह्रीं क्लीं जोगुलाम्बाय नमः महायोगपीठे स्थले तुङ्गभद्रा तटे सूक्ष्मकाशां सदा संवसन्ति महायोगि ब्रह्मेश वामाङ्गसंस्था शरच्चन्द्रबिम्बाम् भज रे जोगुलाम्बा ज्वलद्रत्नवेढुर्य मुक्ता प्रवाला प्रवेयस्तगाङ्गेन कोटेरशोभा सुकाश्मीररेखा प्रभाख्याम् स्वफाले शरच्चन्द्रबिम्बाम् भजे जो गुलाम्बा स्वसौन्दर्यमन्दस्मितामिन्दुवक्त्रा रसत्कञ्जला लिप्तपद्माभनेत्रा परा पार्वतीं विद्युदाभासगात्रा शरच्चन्द्रबिम्बाम् भजे योगुमुलाम्बा गणश्यामपादालसं लोकवेणीम् मनःशङ्करारामपि यूषवाणीम् शुलाक्लिष्ट सूक्ष्माघ्य पद्माभपाणिम् शरच्चन्द्रबिम्बा भजे जोग्मुलाम्बा सुधापूर्णगांगे गाङ्गेय कुम्भस्तनाड्यां लसत्पीतकोशेय स्वकट्यां गले रत्नमुक्तावले पुष्पहाराम् शरच्चन्द्रबिम्बां भजे जोगमुलाम्बा शिवां शाङ्करीं सर्वकल्याणशीलां भवानीं भवाम्भोनिधिर्धेव्यनाकां कुमारीं कुलोत्तारिणीं मादिविद्यां शरच्चन्द्रबिम्बां भजे जोगमुलाम्बा सत्किङ्किणीं नू पुरापाद पद माम् महायोगि वृन्दैः सदा सूयमानां परं वेद विद्भिः भजे जोग हरे सोदरिं हव्यवाहा स्वरूपा प्रसन्नं प्रसन्नार्तिहन्त्री प्रसिद्धाम् महासिद्धबुद्ध्यादिवन्द्याम् परेशम् शरच्चन्द्रबिम्बाम् भजे जोगुलाम्बाम् इदम् जोगुलाभ्याम्ष्टकं यः पठेद्वा प्रभाते निशार्देर तथा शुद्धचित्तः पृथिव्याम् परम् सर्वभोगांष्टभुक्त्या श्रियम् मुक्ति दिव्याम् प्रसिद्धः देव्यां प्रसिद्धा ॐ नमयती